तेन श्रुत्वा तद्वचनं क्रूरम् आत्मापहरणोपमं वैदेही शोकसंतप्ता हुदाशरमुपागमत् मङ्गलाभिमुखी तस्य शान्तदासीत् महाकवेः श्रद्धे मुहूर्तवत् वैदेही शोकसंतप्ता हुदाशरमुपागमत् मङ्गलाभिमुखी तस्य शान्तदासीत् महाकवेः उपतस्थे विशालाक्षी प्रियता हत्यवाहनं यद्यस्ति पतिशुश्रूषा यद्यच्चरिततपः जला வந்து பதஞ்சப்படுறார் பதிசுஸ்ரூஷா எஸ்தி பதிசுஸ்ரூஷா படுறது உண்மையானால் எஸ்திச்சரித்தபஹை சரித்தம் உண்மையானால் எதிவா அஸ்தேகவத்ரீத்வம் சீதோபவஹனுமதः ஏகவத்ரீத்வம் உண்மையானால் சீதோபவஹனுமதः அனுமானுக்கு சீதமாக இருக்க வேண்டியது எதிகஸ்திதன க்ரோதः தஸ்மையம் ததி மையஸ்தி மதः यदि वा भाग्यशेषो मे सीतो भव हनुमतः यदि मां वृत्तसम्पन्नां तत्समागमनालनां सविधानात् धर्मात्मा सीतो भव हनुमतः यदि मां तारयेदार्यः सुग्रीवस्तत्सङ्करः यः उत्तरपुणं कापातः अस्मान् दुःखाम्बसम्रोधात् सीतो भव हनुमतः ततस्तीक्ष्णाचरव्यग्रः पुनक्षणशिखो नलः ज्ज्वालमृगसावाभ्याः संसन्निव शिवं कपेः हनुमज्जनकश्चापि उच्छानयतो निलः ओ स्वास्थ्यकरो देव्याः प्राणेयानिलशीतलः बलक्यमाने जलाङ्गोले चिन्तयामास वानरः प्रदीप्तोऽग्रयं कस्मान्नमां दहति सर्वतः कृष्यते च महाज्वालो न करोति न चमेरजं चित्रस्यैव सम्पादो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदं व्यक्तं चित्भ्रष्टं प्लवतामया रामप्रभावादाश्चर्यं पर्वतश्चरितां पदौ यदि तावत् समुद्रस्य मैनाकस्थितिः धीमतः रामार्थं सम्भ्रमस्तात् किमर्थं न करिष्यति सीतायाः संशयेन तेजसा राघवस्य च चतुष्टुमसख्येन नमां दहति पावकः भूयश्च चिन्तयामास मुहूर्तं कविकुञ्चरः उत्पपाताकवेगेन ननादत महाकविः पुरद्वारं ततः श्रीमान् शैलशृङ्गविवोन्नतं विभक्तरक्षसंवादं विभक्तरक्षसंवादमाससार्धनिलात्पदः सभूत्वा शैलसङ्कारः क्षणेन पुनरात्मवाद संस्कृतां परमां प्राप्तो बन्धनान्यवसादयत् विमुक्तश्चाभुव श्रीमान् पुनः सपर्वतसन्निभः वीक्षमान् तदसे परिगं तोरणास्तं संगृह्य महाबाहु कालायन परिष्कृतं रक्षतस्तान् पुनः सर्वान् सूदयामास मारुतिः सतान् निहत्वा रणकण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गोलाकृताच्छिमानि प्रकाशदादित्यैवार्चिमानि सतान् निहत्वा रणकण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गोला